संगच्छध्वं संवदध्वं संवो मनांसि जानताम्। देवा भागं यथा पूर्वे संजानाना उपासते। समानो मंत्रः समितिः समानि समानं मनः सह चित्तमेषाम्। समानं मंत्रम् अभिमन्त्रयेवः समानेन वो हविषा जुहोमि। दर्शकाः नमस्काराः। वार्तावल्याः नवाङ्कम् आदाय पुनः आगताः वयम्। अहमस्मि लता। अहं च अस्मि गवीश द्विवेदी। समीक्षकाः कार्यक्रमस्य समारंभे ऋग्वेदे निहितस्य संघटन सूक्तस्य मन्त्रद्वयं भवद्भिः श्रुतम्। अथ सूक्तमेतत् परिवारे समाजे संसारे सम्पूर्णे जीवने एव परस्परं संघटनभावम् ऐक्यभावं च बोधयति। अतएव तु ऐक्यमनसा चिन्तितम् एकत्वभावद्योतकं कार्यं सदैव सफलतां समधिगच्छति। सत्यं ब्रवीति। समीक्षकाः एतादृशैः ज्ञानप्रदैः आचर्यमाणैः विचारैः विस्तृतमस्ति भारतीयं संस्कृतं साहित्यम्। आयान्तु तावत् अद्यतनाङ्कस्य शुभारम्भं ऋग्वेदे उद्धृतेन सुवचन संवलितेन सुभाषितेन एव कुर्मः। न वा उमां वृजने वारयन्ते न पर्वतासो यदहं मनस्ये मम स्वनानत् कृतधुकर्णो भयात एवेदनुध्यनिकरणः समे जात। आपके आत्मविश्वास की शक्ति गहन है। कोई भी शरीर आपके आत्मनिर्णय को कुचल नहीं सकता। बड़े पहाड़ के आकार की बड़ी बाधाएं भी आपके मार्ग में बाधा नहीं डाल सकती। आप सूर्य से अधिक शक्तिशाली हैं, बशर्ते आपके पास आत्मा या इच्छा शक्ति हो। Profound is the power of your self-confidence. Nobody can crush your self-determination. Even big obstacles of the size of big mountain cannot obstruct your path. You are more powerful than sun, provided you have strength of the soul or willpower. आत्मशक्ति बलेन इच्छा शक्ति बलेन वा सकलमपि कार्यं सिद्ध्यति इत्येव शिक्षयति अद्यतनः सुभाषित संदेशः। अथ को नु स्मरति आत्मबल विषयकं मृच्छकटिके समुद्धृतं श्लोकमेकम्। तत्किम्? श्लोकः अस्ति य आत्मबलं ज्ञात्वा भारं तुलितं वहति मनुष्यः तस्य स्खलनं न जायते न च कान्तारगतो विपद्यते। दर्शकाः मन्ये आत्मशक्ति संभृतैः जनैः संसाधितं गतिविधिबोधकम् अग्रिमं प्रभागं नूनमिह स्मरन्ति भवन्तः। दर्शकाः सर्वथा समुचितमस्ति भवताम् अनुमानम्। प्रवाहि वार्ता भागः एव अस्ति अधुना कार्यक्रमस्य अग्रिमः अंशः। तावत् प्रस्तूयन्ते जागतिकाः गतसाप्ताहिक्यः प्रवाहि वार्ताः। प्रधानमंत्री नरेंद्र मोदी राजस्थाने प्रायः 500 कोटि रूप्यकाणां विकास परियोजनाः राष्ट्राय समर्पितवान्। तावत् मध्यप्रदेशे प्रधानमन्त्रिणा सार्ध-12 कोट्यधिक मुद्रायाः विभिन्नानां विकास परियोजनानां शिलान्यासोद्घाटनं विहितम्। अत्रान्तरे मध्यप्रदेशस्य युवानः राज्यस्य विकासयात्रायाः सततं प्रवर्तनाय तेन परामृष्टाः। प्रधानमन्त्रिणा नरेंद्र मोदिनः अध्यक्षतायां केन्द्रीय मन्त्रिमण्डलेन उज्ज्वला योजनायाः लाभार्थिभ्यः एलपीजी इति वातीन्धनमूल्ये 100 रूप्यकाणाम् अल्पतापरम् अर्थसहायता प्रदानं निर्णीतम्। केन्द्रीय मन्त्री अनुराग सिंह ठाकुरः उक्तवान् रक्षाबन्धन पर्वणि अपि वातीन्धनमूल्येषु 200 रूप्यकाणां न्यूनता कृता आसीत्। इत्थम् उज्ज्वला योजनायाः लाभार्थिभ्यः प्रदीयमाना अर्थसहायता साम्प्रतं यावत् आहत्य 300 रूप्यकात्मिका अभवत्।
केन्द्रीय गृहमन्त्री अमित शाहः उत्तराखण्डे मध्यक्षेत्रीय परिषदः 24तमस्य उपवेशनस्य अध्यक्षतां समाचर्य राष्ट्रहितस्य अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु चर्चां कृतवान्। सः उत्तराखण्डे 49तमे अखिल भारतीय आरक्षि विज्ञान सम्मेलने अपि सहभागितां समाचरितवान्। वित्तमन्त्री पदासीनायाः निर्मला सीतारमण वर्यायाः अध्यक्षतायां नवदिल्ल्यां वस्तुसेवाकर परिषदः 52तमम् उपवेशनम् आयोजितं गतम्, यत्र वस्तुसेवाकर सम्बद्धेषु विषयेषु अनेके महत्त्वपूर्णाः निर्णयाः विहिताः। इतः पूर्वम् अगस्ट मासस्य 2 दिनाङ्के अपि वस्तुसेवाकर परिषदः मन्त्रणा आयोजिता आसीत्। 200 रूप्यक मुद्रायाः परिवर्तनस्य अन्तिमे दिने भारतीय रिजर्व बैंक इत्येतेन उक्तं यत् मुद्रा परिवर्तनार्थम् अक्टोबर् मासस्य 7 दिनाङ्कं यावत् समयसीमा अग्रे सारिता आसीत्। रिजर्व बैंक इत्यस्य अनुसारं 200 मुद्रायाः प्रायः 12,000 कोटि रूप्यकाणि साम्प्रतमपि सन्ति व्यवहारे। मेक्सिको देशे बसयान दुर्घटनायां 16 प्रवासिनः मृताः, प्रायः 27 जनाः च व्रणिताः जाताः। एषा दुर्घटना संयुक्तराज्यामेरिका मेक्सिको सीम्नि दुरापन्ना। इस्राएल देशम् आलक्ष्य हमास इत्यातङ्कवादी संघटनेन प्रचण्डाक्रमणं कृतम्। इस्राएल देशस्य रक्षामन्त्रालयेन आतङ्किनां तत्र अवैध प्रवेशस्य पुष्टिः कृता। हमास इत्येतेन आतङ्कि संघटनेन तावत् आक्रमणस्य उत्तरदायित्वम् अभिस्वीकृतम्। एशिया क्रीडासु भारतेन ऐतिहासिकं श्रेष्ठ प्रदर्शनं कृतम्। शताधिकानि पदकानि समर्ज्य भारतेन नवोपलब्धिः समर्जिता। राष्ट्रपतिना प्रधानमन्त्रिणा च एशिया क्रीडासु भारतस्य शताधिकपदकार्जनम् ऐतिहासिकोपलब्धित्वेन प्रतिपादितम्। समेऽपि क्रीडकाः च वर्धापिताः। प्रवाहि वार्ताः मानवानां विना विरामं कार्यगतिं कार्यकुशलतां वा सन्दर्शयन्ति। असन्देहम् अहोरात्रं कार्ये रतिः नैव भवति सरला। कार्ये कुशलता सफलता वा कर्मयोगेन एव प्राप्नोति। योगो नाम अत्र भवता उच्चारितं भोः। योगस्य माहात्म्यं तु स्वयं भगवान् श्रीकृष्णः अपि उपदिशति। योगः कर्मसु कौशलमिति। समुचितम्। योगस्य एतादृशं महनीयं महत्त्वं विचार्य एव यथा आवश्यकं विश्वस्तरीयाः योगस्य अनेके कार्यक्रमाः आयोज्यन्ते। तर्हि आयान्तु दर्शकाः, सद्यः एव आयोजितम् एकं योग कार्यक्रम परकं वृत्तमेकम् इह अवलोकयन्तु। वसुधैव कुटुम्बकम् इत्येषः भारतीय संस्कृतेः मानवतायाः च सिद्धान्तः अस्ति। एतं सिद्धान्तं स्वीयादर्शत्वेन स्वीकृत्य भारतीयं योगसंस्थानं विगतेभ्यः 57 वर्षेभ्यः सततं जनकल्याणपराणि कर्माणि समाचरति। सर्वे भवन्तु सुखिनः इत्येतदेव वचनं भारतीय योगसंस्थानस्य अस्ति प्रेरणाधाररूपम्। भारतीय योग संस्थानेन समये समये जनहितपरकाः अनेके योग कार्यक्रमाः समायोज्यन्ते। अत्रैव क्रमे तावत् एतेन भारतीय योग संस्थानेन अक्टोबर् मासस्य 2 दिनाङ्के दिल्ली स्थिते छत्रसाल क्रीडाङ्गणे स्वीयः 57तमः योग दिवस समारोहः आयोजितः, यस्मिन् 10,000 योग साधकाः सहभागितां समाचर्य सममेव योगं कृतवन्तः। भारतीय योग संस्थानस्य स्थापना स्वर्गीय श्रीलाल प्रकाशेन भारतीय संस्कृतेः संरक्षणार्थं संवर्धनार्थं च कृतासीत्। साधकाः शारीरिक मानसिक आध्यात्मिक नैतिक चारित्रिक रूपेण लाभान्विताः भूत्वा निरामयानन्दानुभवं प्राप्नुवन्ति। एतद् भारतीयं योग संस्थानं योगस्य प्रसाराय 8 वर्षतः योगमञ्जरी इति त्रैमासिकीं पत्रिकामपि आङ्ग्ल हिन्दी भाषयोः प्रकाशयति। अस्यां पत्रिकायां योग विशेषज्ञैः साधकैः च अनुभवजन्यलेखाः प्रकाश्यन्ते। एतेन भारतीय योग संस्थानेन अन्यानि अपि योगाश्रमानुसन्धान केन्द्राणि स्थापितानि सन्ति। अत्र हि अखिल भारतीय स्तरे प्रान्तीय क्षेत्रीय स्तरयोः च प्रशिक्षण शिबिरायोजनेन अथ नैपुण्य कक्षा अष्टांग योगाधृतैः संगोष्ठ्यादि माध्यमैः कुशाग्र गृहस्थानां निपुण योग शिक्षकाणां च निर्माणं क्रियते।
जीवने आध्यात्मिकोन्नतये शारीरिक मानसिक स्वास्थ्यमुद्दिश्य सर्वैः सर्वथा एव योगमार्गः अनुकरणीयः इति धिया भारतीय योग संस्थानेन अधिविश्वं विधीयमानः योग प्रसार परः पदक्षेपः नूनं हि अस्ति भृशं श्लाघनीयः। वार्तावली वृत्तं डीडी न्यूज़। उत्तमं वृत्तं दर्शकाः साम्प्रतम् अग्रे सरामः पुनरपि आकर्षकं ज्ञान विज्ञान संवलितं प्रेरणाप्रदं क्रमं च अत्र प्रस्तुमः। आम साक्षात्कारक्रमस्य प्रसारणं करिष्यते अस्माभिः अधुना। संवादक्रमे अत्र अतिथिरूपेण अस्मान् उपकरोति संस्कृताचार्यः प्रोफेसर मिथिला प्रसाद त्रिपाठी वर्यः। अवलोकयन्तु नारायण दत्तेन सह आचार्यस्य संवादविशेषम्। अद्य दिष्ट्या वयं स्मः इन्दोरनगरे, यत्र अस्मत्समक्षं राजन्ते आचार्य मिथिला प्रसाद त्रिपाठिनः, ये साहित्यापरपर्यायभूताः अपि सन्ति। आचार्याः नमो नमः। साहित्यापरपर्यायभूतः भवान् वस्तुतः साहित्यं प्रति भवदीयं योगदानं यदस्ति तद् नूनं प्रशंसार्हं, सर्वे प्रशंसन्ति। देशे येपि संस्कृतविद्वांसः साहित्यविद्वांसः ये सन्ति तेषु भवान् नूनम् अग्रगण्यः। तर्हि आदौ अहम् एतदेव ज्ञातुकामः यत् कथमिव साहित्ये भवदीयं योगदानम् अस्ति, तत्र विशेषता का अस्ति, सामान्यदर्शकान् कृपया भवन्मुखादेव ज्ञापयतु इति। साहित्यं जीवने अत्यन्तम् आवश्यकम् अस्ति। कस्यापि नेतुः चरित्रम् आलम्ब्य यदा वर्णनं भवति तदा समग्रस्य समाजस्य वर्णनं भवति। समाजे ये जनाः निवसन्ति सम्यक् अधीताः, ये अनधीताः सन्ति, साक्षराः निरक्षराः, तेषां स्त्रियः वा सर्वेषां तत्र अवगमनं भवति। तेन समाजस्य व्यवहारज्ञानं भवति। मम मनसि अध्ययनकालतः एव समेषां साहित्यिकानां प्रभावः वरीवर्ति स्म। यं कमपि श्लोकमहं पठामि तस्मिन् श्लोके छन्दोदृष्ट्या, तस्य कथनदृष्ट्या, प्रयोगदृष्ट्या बहु प्रभावः मम मनसि समभूत्। अतएव मम मनसि यदा कदा एवं उत्पन्ना भवति कथं न छन्दोबन्धलेखनं करणीयं। साहित्याचार्य परीक्षायां मया अन्तिमं प्रश्नपत्रं तावत् छन्दोबद्धमेव लिखितम् आसीत्। अतएव बाल्यकालेदेव आकर्षणम् आसीदेव राघवीयम् इति महाकाव्यं 31 सर्गमितं मन्ये 48 चतुस्सहस्र इतोपि 800 अधिकं श्लोकाः तत् सन्ति। अथापि 31 विध छन्दसां प्रयोगः तत्र अस्ति। अतएव इदानीं सः प्रकाशने अस्ति। मन्ये अस्मिन् वर्षे तस्य प्रकाशनं भविष्यति। विविधानि सन्ति तावत् अन्यानि काव्यानि, शतककाव्यानि, 13 शतककाव्यानि सन्ति। अथापि महिम्नस्तोत्राणि सन्ति, 13-14 स्तोत्राणि सन्ति। अथापि एकः अधिरघु इति नामकः एकं काव्यम् अस्ति। तत्र मन्ये 250 मितानि सन्ति पद्यानि। तत्र एकमपि अक्षरं दीर्घवर्णनं नास्ति, सर्वं लघुवर्णं, सर्वत्र लघुवर्णमयम् अस्ति काव्यम्। अथापि इदानीमपि लेखने मम अभिरुचिः अस्ति। प्रायशः प्रतिदिनं पद्यनिर्माणं करोमि। विषयः कः अस्ति, कम् विषयम् आश्रित्य करोमि इति अहं न जाने, परन्तु यथा भगवतः कृपा भवति तेषां कृपैव सर्वं साधीयान् भवति। तत्र भवता बहूनि काव्यानि विशिष्टानि लिखितानि इति यथा भवानेव ज्ञापितवान्। अथ तस्मिन् अपि विशेषतः श्रीरामम् आश्रित्य
भवता बहु किमपि लिखितमस्ति, इदानीमपि लिख्यमानमस्ति, तर्हि तस्मिन् विषये अहं विशेषतः ज्ञातुकामः यत् कथमिव श्रीरामसम्बद्धां कथां सामाजिकताम् अपि तत्र विशेषतः सन्दिशति। सामान्यतया प्रथम पंक्तौ ये जनाः वर्णाश्रम धर्मे प्रथम पंक्तौ ये जनाः सन्ति, अंतिम वर्णे ये जनाः सन्ति, एनयोः मध्ये व्यवहारः सम्यक् न भवति समाजे। रामकथायां तदानीन्तने समये चक्रवर्ती सम्राट् आसीत् दशरथः, तस्य सह गुरुः आसीत् वसिष्ठः। प्रथमः नागरिकः वसिष्ठ एव आसीत्, परन्तु चित्रकूटे यदा तावत् निषादः गच्छति, निषादः परिपतति पादयोः दण्डाकारः, परन्तु वसिष्ठः स्वयं उत्थाप्य तम् अंकमालं ददाति। एतेन प्रतीयते एषा अस्मदीया रामकथा प्रथमान्तिम वर्णयोः मेलनं कर्तुं सामाजिक सामरस्यं प्रस्तोतुं साम्प्रतं जागर्ति। तदानीमपि आसीत्, इदानीमपि अस्ति। यदा यदा रामः अयोध्यां परित्यज्य वनं प्रति प्रस्थितः, सर्वप्रथमः यः जनः मिलितवान् सः निषादः आसीत्। निषादः समाजे तथा सम्माननं न प्राप्नोति यथा निषादः स्वयं स्वमुखेनैव समवर्णयत्। परन्तु यदा राम सीतयोः विश्रामकालः रात्रौ आसीत्, लक्ष्मणेन सार्धं सः वार्तारतः आसीत्, सः पृष्टवान् एतादृशः सुकुमारः कथं वनम् आगतवान् अस्ति। तदा लक्ष्मणः तं बोधयति। तस्य एकं पद्यम् अहं श्रावयितुम् इच्छामि। वनचर जना कोल्ला भिल्ला निषाद जनास्तथा अवितुमपि राष्ट्रं स्वं प्रेम्णा वसन्ति यथा वने वटुयति तपः पूता भक्ता मुनि प्रमुखा समे कथमनुवसन्ति थं ज्ञानं विना नृपतिः कथम्। राजा तु भवति, परन्तु राजा न जानाति तदा अन्तिमः जनः कीदृशं व्यवहारं करोति, कीदृशं प्रतिदिनं तस्य दैनिकी चर्या कथं भवति। श्रीरामः लक्ष्मणेन उक्तः, सः असौ निषादः, श्रीरामः रामराज्यस्थापनायाः पूर्वं सर्वत्र गत्वा जनं जनं गत्वा तेषां सुखं दुःखं परिचिनोति, येन तेषां दुःखापनोदनं कृत्वा सुखस्य स्थापनं तत्र भवेत्। सामाजिकी समरसता यदि न भविष्यति तदा रामराज्यस्य स्थापना न भविष्यति। रामराज्यस्य स्थापनायाः उद्देश्यं स्वीकृत्य भगवता श्रीरामस्य वनवास यात्रा जाता। साहित्यं वस्तुतः युगानुसारं विविधायते। नाम अत एव तत्र बहूनि काव्यानि तत्र घटनाक्रमाधारेण विविधायन्ते काव्यानि अपि। तत्र अथ तत्र लक्षणादिषु अपि परिवर्तनं कथञ्चित् जायते वा, यतोहि साहित्यशैल्यः अपि आविष्क्रियमाणाः सन्ति। संस्कृतसाहित्ये अपि हाइकु, सोनेट् इत्यादीनां प्रभावः दरीदृश्यमानः अस्ति। तर्हि एतस्मिन् विषये भवतां किं मतं? परन्तु कविर्यदा वर्णनं करोति तदा शिवाय करोति वर्णनं, सुन्दररीत्या वर्णनं करोति। इतोपि मम मतम् अस्ति, यदि तत्र रसः न भविष्यति तदा काव्यं काव्यं न भविष्यति। यतोहि रस एव तद्ब्रह्म अस्ति। रसो वैशः यं लब्ध्वा यम् आनन्दी भवति, यदुक्तम् अस्ति तदेव सम्यक् अस्ति। यतोहि रसस्य परिभाषा केनापि न दत्ता इति मम मतम्। यतोहि भरताचार्यः अपि कहति का विभावानुभाव व्यभिचारी संयोगात् रसनिष्पत्तिः। रसः कः? रसः कस्मात्? सः कथयति रसः आस्वाद्यत्वात्। तत्तु रसः किमस्ति तदेव स्मर्यते। रसो वैशः, रसस्य व्याख्या नास्ति। रसः आनन्दः। आनन्दस्य उत्पत्तिर्केन भवति? यदि सोनेट् द्वारा भवति, यद्वा ये या रचनाः क्रियन्ते ताभिः भवति,
तत्तु भवतु नाम। जनाः सोनेट हाइकु इत्यादि कवितां स्मरन्ति न वा स्मरन्ति, परन्तु एतेषां कवीनां छन्दो वैविध्ययुक्तानां कवितानां स्मरणं सर्वेषां संस्कृतज्ञानां मुखे वरीवर्ति एव। आचार्य, यथा गोकुलनाथोपाध्यायेन अपि दोहा चौपाई इत्येषां छन्दसाम् अनुकरणं कृतं। तत् दोहा चौपाई कवित्त सवैया यत् हिंदी छन्दांसि सन्ति तेषां छन्दसाम् अनुकरणं तु शोभते एव। तथैव वैदेशिकानामपि स्यात्। वैदेशिकानां छन्दा तु वैदेशिकानां कृते भवतु, तेषामेव सुखाय भविष्यति। मम तु एवमेव प्रतिभाति, संस्कृतस्य चेत् विद्वान् भवति, कविर्भवति तावत् तान् अनुसृत्य एव करोतु। ये नवीनां पद्धतिम् अनुसृत्य कुर्वन्तु नाम भवन्तु ते प्रसन्नाः। परन्तु अस्माकं परम्परायाः पालनं यावत् छन्दो विधानं न भवति तावत् तस्य पालनं न भविष्यति। एकाक्षरात् आरभ्य न जाने 30 अक्षराणि भवन्ति तावत् छन्दसां निर्माणं तदानीं भवति स्म। इदानीम् अनेकेषां छन्दसां निर्माणमेव न भवति। आचार्य, वस्तुतः पाण्डित्यपरम्परायाः अन्वयनं प्रदेशतः नाम प्रदेशम् उद्दिश्य क्रियते। यथा काशीपाण्डित्यपरम्परा अस्ति, जयपुरपाण्डित्यपरम्परा अस्ति, तथैव दक्षिणेषु अपि तत्र क्षेत्रेषु अस्ति एव। तथैव अद्य वयम् मध्यप्रदेशे स्मः। तर्हि मध्यप्रदेशेपि नाम यथा संस्थादीनां नामानि कालिदासम् आश्रित्य, पाणिनिं, पतञ्जलिं च आश्रित्य एवं तत्र मया लक्ष्यमाणानि सन्ति संस्थानानां नामानि। तर्हि पाण्डित्यपरम्परां मध्यप्रदेशगताम् अहं वस्तुतः ज्ञातुकामः। पूर्वं तु मध्यप्रदेशे एतादृशी परम्परा आसीत्। तावत् मध्यप्रदेशस्य पूर्वोत्तरभागे रेवा जिला वर्तते, रेवा मण्डलम् अस्ति। तत्र महाराजः विश्वनाथसिंहः आसन्। वाल्मीकि रामायणस्य तात्पर्यतरणि संदर्भ नाम्नी एका टीका वर्तते, जो इदानीं विलुप्तप्राया वर्तते। तस्य रससम्प्रदायम् आश्रित्य तस्य व्याख्यानम् अस्ति समग्रम्। अथ च राधावल्लभीय मतप्रवर्तक ब्रह्मसूत्र भाष्यं तेन लिखितं। तत्र यावत् कालपर्यन्तं गोपी भावस्य प्राप्तिर्न भवति तावत् कालपर्यन्तं श्रीराम मंत्रस्य पात्रतैव न भवति इति तावत् संहिता ग्रन्थानाम् उद्धरणं दत्वा तैः प्रतिपादितं। यदि भगवतः कृपा स्यात्, सर्वकारः अपि चिन्तयेत्, एतादृशान् विदुषः तत्र आगत्य स्थापयेत्, तदा तु किञ्चित् भविष्यति मध्यप्रदेशस्यापि कल्याणम्। आचार्य, अत्र भवता वार्तावल्याः साक्षात्कारक्रमाय विशिष्टः समयः स्वकीयः दत्तः। तदर्थम् अहम् अत्र भवते पुनरपि धन्यवादान् समर्पयामि, अथ पुनर्नौमि। नमो नमः। वार्तावली एवं विधं कार्यं करोति इति तु तस्याः कृतेपि आभारं व्यनज्मि। अस्तु अस्तु, पुनरपि नौमि। ज्ञानप्रदः संस्कृत प्रतिष्ठापनपरः च संवृत्तः एषः संवादः। अधुना तत्र भवतां दर्शकानां कृते संस्कृतसङ्गीतयोः सम्बन्धद्योतनपरा मनोहारिणी च नृत्यप्रस्तुतिः अत्र प्रस्तूयते। प्रसीद प्रसीद महादेव, नमस्ते नमस्ते विभो विश्वमूर्ते, नमस्ते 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 चिदानन्दमूर्ते, नमस्ते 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 तपोयोगगम्य, नमस्ते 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 श्रुतिज्ञानगम्य, नमस्ते नमस्ते श्रुतिज्ञानगम्य, नमस्ते नमस्ते श्रुतिज्ञानगम्य, नमस्ते
नमस्ते श्रुतिज्ञानगम्य शिवोऽहं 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 सुमधुरं संगीतं दर्शकाः संस्कृत संगीतम् एतत् आस्वादयन्तः तत्र भवन्तः कार्यक्रमस्य विषये भवतां प्रतिक्रियाः अपि अवश्यं प्रेषयन्तु। तावत् अद्यतने अंके अधुना विरामं संघोषयन्तः अत्रैव विरमामः। नमामः च वयं पुनरागमनाय नमो नमः। गिरीशं गणेशं गले नीलवर्णं गिरीशं गणेशं गले नीलवर्णं गवेन्द्राधिरूढं गणातीतरूपं गवेन्द्राधिरूढं गणातीतरूपं भवं भास्वरं भस्मनाभूषिताङ्गं भवानीकलत्रं भजे पञ्चवक्त्रं भवानीकलत्रं भजे पञ्चवक्त्रं भवानीकलत्रं भजे पञ्चवक्त्रम्